व्याख्या मुद्रां करसरसिजे पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुंडरीके निषण्णः अम्लान श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागतीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपठनस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। पूर्वदिने इतरेतरान्योन्योपपदाच्च इति सूत्रस्य व्याख्यानं सञ्जातम् आसीत्। अद्य विपराभ्यां जेः इति सूत्रस्य व्याख्यानं विद्यते। एतानि सूत्राणि आत्मनेपद नियामकानि वर्तन्ते इत्यस्य पूर्वमेव चर्चयितो हि आत्मनेपद आत्मनेपदम् इति सूत्रादेव आत्मनेपद नियमनस्य एतत् प्रकरणं प्रचलति। तत्र अद्य सूत्रं वर्तते यत् पूर्वम् अस्माभिः कथितं यत् विपराभ्यां जेः। विपराभ्यां जेः इति सूत्रस्य तात्पर्यं भवति यत् द्विपूर्वकात् परापूर्वकात् जे धातोः स्थाने भीतः यः लकारः तस्य स्थाने आत्मनेपदस्य नियमनं भवति। तेन विजयते पराजयते। एवं तत्र उदाहरणं भवतः एतस्य सूत्रस्य। अत्र वस्तुतः भाष्यकारेण किं विचारितं वर्तते इति तावत् अस्माभिः उच्यते। अत्र वार्तिककारः कथयति विपराभ्यामित्युपसर्गग्रहणम्, अर्थात् वि इति पदेन परा इति पदेन तत्र उपसर्गसंज्ञकयोः अनयोः ग्रहणं करणीयम्। अत्र प्रश्नः कथम् इत्थम् उत्थितः यत् एताभ्यां पदाभ्याम् उपसर्गयोः ग्रहणं करणीयम् इत्यस्मिन् विषये तत्र उच्यते यत् विशब्दः पराशब्दः एते उपसर्गभिन्नाः अपि प्रसिद्धाः सन्ति। तत्र मुख्यरूपेण पराशब्दः यदा तस्य दृष्ट्वा परां कान्तिम्, अत्र पराम् इति उदाहरणं वर्तते। परं ब्रह्म इत्यत्र परं शब्दः उल्लिखितः वर्तते। तस्यैव स्त्रीत्वपेक्षायां टापि सति परा इति भवति। एवमेव विशब्दोऽपि तत्र पक्षिवाची रूपेण प्रसिद्धः वर्तते। विराट नगरे रम्ये नाचक कीचकादुपकीचम् इत्यत्र विः आट् एवं रूपेण तत्र विग्रहः वर्तते। तत्र विः इति पक्षः शब्दः तत्र पक्षि अर्थे वर्तते। फलतः एवं रूपेण अत्र तादृशः विचारः उपस्थितोऽस्ति। अतएव अत्र तत्र प्रश्नः भवति अत्र वि इति पदेन परा इति पदेन उपसर्गयोर्ग्रहणं वा स्यात् सामान्ययोः शब्दयोर्वा। यतोहि अत्र धातोः पूर्वम् उपसर्गाणामेव प्रयोगः भवति इति कृत्वा द्विपराभ्याम् अत्र शब्दाभ्याम् उपसर्गाभ्यामेव ग्रहणं करणीयम्, अन्येषां ग्रहणं न करणीयम् इति तात्पर्यम्। अतएव अत्र उच्यते विपराभ्याम् इति उपसर्गग्रहणम्। उपसर्गग्रहणं कर्तव्यम् इह मा भूत् पराजयति सेना। पराजयति सेना इत्यत्र परा सेना जयति एवं रूपेण तस्य विग्रहस्य तत्र अन्वयः स्यात्। किन्तु प्रयोगः तत्र भवितुम् अर्हति तथा परा इति पृथक् पदं, जयति इति पृथक् पदं, सेना इति पृथक्। परा जयति सेना अर्थात् परा सेना जयति एवं रूपेण तस्य तात्पर्यम् आगच्छेत्। किन्तु प्रयोगः तथा भवितुम् अर्हति परा जयति सेना इति।
अत्रापि अन्यथा चेत अत्र उपसर्गाणां ग्रहणं न स्यात् पराजयते सेना इति स्यात् अतएव अत्र उपसर्गग्रहणं करणीयं भवति। अत्र प्रश्नः भवति किम् उपसर्गाभ्यां विपराभ्यां जेः इति सूत्रं वा स्यात् तर्हि यदा उपसर्गाभ्यां ग्रहणं करणीयम् उपसर्गाभ्यां विपराभ्यां जेः इति सूत्र करणीयं स्यात् येन बीति पदेन तस्य पक्षिवाचकस्य ग्रहणं न स्यात् परा इति पदेन तत्र विशेषणरूपस्य परा इति शब्दस्य ग्रहणं वा न स्यात् तदर्थमत्र उपसर्गाभ्याम् इति ग्रहणं करणीयं वा इति प्रश्नः भवति। तदेव तत्तर्हि कर्तव्यम् इति भाष्यकारः वदति। पुनः समाददति भाष्यकारः न वक्तव्यम् यद्यपि तावद् अयं पराशब्दः दृष्टापचारः उपसर्गश्चात् उपसर्गश्च यद्यपि अयं तावत् अयं पराशब्दः दृष्टापचारः दृष्टः अपचारः व्यवहारः इति दृष्टापचारः दृष्टः अपचारः व्यवहारः यस्य अर्थात् तादृश व्यवहारः तस्य दृष्टः यत् उपसर्गेऽपि तादृशः परा इति उपसर्गशब्दः वर्तते परा इति विशेषणवाची शब्दोऽपि वर्तते दृष्टापचारः पराशब्दः उपसर्गश्च अनुपसर्गश्च अयं खलु विशब्दो अदृष्टापचारः किन्तु अयं विशब्दः कुत्रापि उपसर्ग भिन्नतया तस्य स्वरूपं प्रयोगो न दृश्यते इति भाष्यकारः कथयति। अयं खलु विशब्दः अदृष्टापचारः उपसर्ग एव एतस्य तादृशः प्रयोग उपसर्गः अन्यत्र न विद्यते अस्य कोऽन्यः द्वितीयः सहायः भवितुमर्हति अन्यदतः उपसर्ग अतः वि इत्यस्य यदा तत्र कश्चन सहायकः भवति अन्यः भवति शब्दः तत्र द्वितीयः कः स्यात् सहायः यः उपसर्गः एव स्यात् अतः सहचरिता सहचरितो सहचरितस्यैव ग्रहणम् इति नियमस्य सत्त्वात् तत्र वि इति सहचारेण द्वितीयः यः परः शब्दः सोऽपि उपसर्गः एव गृहीतः भवति अन्यः कश्चन गृहीतः न भवति फलतः अत्र विपराभ्याम् इति कथनेन उपसर्गाभ्यां विपराभ्यामेव जे धातोः आत्मनेपदस्य निवर्तते इत्यर्थः सम्पद्यते तदर्थम् उपसर्गस्य ग्रहणं न करणीयम् इति तात्पर्यम्। अतएव अत्र तद्यथा अस्य गोर्द्वितीयेनार्थः अस्य गोर्द्वितीयेनार्थः इति गौरेव उपादीयते नाश्वः न गर्धभः इति लोकेऽपि तादृशः प्रयोगः वर्तते। अत्र गौर्द्वितीयेन अर्थः यदा उच्यते अत्र गौर्द्वितीयेन अर्थः द्वितीयेन अत्र गौरेव गृह्यते कश्चन अन्यः न गृह्यते नाश्वो न गर्धभः इति भाष्यकारेण उक्तं। तात्पर्यं यः प्रथमः भवति तस्य द्वितीयः अपि स एव भवति। अत्र वीतिनेन उपसर्गस्य ग्रहणं क्रियते चेत् तर्हि द्वितीयोऽपि उपसर्गः एव गृहीतः स्यात् कश्चन अन्यः न गृहीतः स्यात् इति कृत्वा अत्र सहचरिता सहचरितो सहचरितस्य ग्रहणमिति न्यायेन तत्र उपसर्गस्य ग्रहणं भवति फलतः अन्यत्र दोषः नास्ति। अत्र कैयटः एतद् भाष्यं व्याचक्षाणः किञ्चित् अत्र स्वकीयं विवरणं प्रस्तौति। पक्षिवाची तु यो विशब्दः तस्य नपुंसकत्वाभावात् पुंसि विभक्त्या व्यवधानात् वेरनन्तरो जयतिर्न संभवति। अर्थात् पक्षिवाची यो विशब्दः सः पुल्लिङ्गः वर्तते नपुंसकलिङ्गः नास्ति। विपराभ्याम् इत्यत्र वि इति कथनेन तत्र वि पृथक्तया यदा स्यात् तदा विः इति प्रयोगः स्यात्। विः जयते विः जयति एव रूपेण वा स्यात्। तत्र वि जयति एव रूपेण प्रयोगः न भवितुमर्हति यतोहि वि इति रूपम् एव न भवति
तस्य पुंस्त्वात् यथा पूर्वम् अस्माभिः उक्तं विराट नगरे रम्यकी चकादुकीख्यं तत्र विः आट् इति छेदः तत्र वि इति प्रथमान्तं पदं पुल्लिङ्गं च वर्तते। तो एवं वि शब्दः तस्य नपुंसकत्वाभावात् पुंसि विभक्त्या व्यवधानात् पुल्लिङ्गे सति तत्र विः इति स्यात् वि इति रूपं न स्यात् विभक्ते व्यवधानं स्यात् व्यवधानात् वेः अनन्तरा जयति न संभवति वि इत्यस्य अनन्तरं जयति इति प्रयोगः न भवितुमर्हति। बहुवि जयति वनं यदा इत्थं क्रियते बहवः वयः पक्षिणः यस्मिन् वने तद्वनं बहुवि वनम् एवं स्वरूपमस्ति। तत्र बहुवि जयति वनम् इति प्रयोगः अत्र वि इति भवितुमर्हति। तर्हि कथं भवान् कथयति तत्र तादृशः प्रयोगः न भवितुमर्हति। अत्रोच्यते कैयटः कथयति अत्र जहस्वार्थायां वृत्तौ वेः आनर्थक्यात् इह चार्थवतः ग्रहणात् अजहस्वार्थायां तदर्थस्य उपसर्जनत्वात् अग्रहणम् उच्यते। अत्र बहुवि इत्यत्र वि इति यत् पदं वर्तते बहुवि इत्यत्र तत्समस्तं पदम् तत्समस्तात् अत्र जहत्स्वार्थावृत्तिः स्वीक्रियते। जहस्वार्थायां वृत्तौ समुदायः एव अर्थवान् भवति तस्य एकदेशः अनर्थकः भवति। अत्र च तत्र अर्थवतः ग्रहणे अर्थवतः एव ग्रहणं भवति अनर्थकस्य ग्रहणं न भवति अर्थात् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषायाः समाद्धेतोः अत्र वि इति पदस्य ग्रहणं तथा न भवितुमर्हति। फलतः वि जयति इति प्रयोगस्य कुत्रापि आपत्तिः न भवति। चेदुच्यते तत्र संबोधने यद् वि इति पदं तस्य ग्रहणं तत्र भवितुमर्हति तदपि न। संबोधने तत्र वे इति रूपं स्यात् यथा हे हरे इति भवति तथैव वे इति रूपं स्यात् वि इति रूपं न भवितुमर्हति। वे इति रूपान्तरयुक्तत्वात् तत्र गृह्यते। एकदेशविकृतस्य अन्यत्वात् वि शब्द एव अयं चेत् इत्थं कश्चन भक्ति तदपि न। यतोहि विः इत्यस्य विभक्त्यन्तस्य वे इति विकारः न तु वि इति शब्दस्य इति अदोषः अर्थात् अत्र तस्य ग्रहणं भवितुमर्हति। इत्थं बहुविधा तस्य प्रश्नान् उत्थाय एकस्य समाधानम् अत्र कैयटेन दत्तं यत् वि इति स्वरूपं पृथक्तया न भवितुमर्हति। अतएव भगवता भाष्यकारेण उक्तं यद्यपि तावत् अयं पराशब्दः दृष्टापचार उपसर्गश्च अयं खलु विशब्दः अदृष्टापचारः उपसर्ग एव रूपेण प्रतिपादितः। यद्यपि एतस्य विषये नागेशः किमपि स्वकीयं व्याख्यानमपि विचारयति सः कथयति यत्र पक्षिवाचक वि शब्दस्य अनुसर्गस्यापि सत्वात् इति पक्षित्याः उपसर्गः द्योत्येन अर्थेन अर्थवान् इत्यर्थः। अतएव अर्थवतः एव शब्दस्य ग्रहणं भवति अनर्थकस्य ग्रहणं न भवितुमर्हति। किन्तु एतस्मिन् पक्षे अत्र बहुवि इत्यत्र यद्यपि वि इति न संभवति इति पृथक्तया तस्य अर्थवत्वाभावात् ह्रस्वार्थवृत्तो इत्युक्तवान् कैयटः तस्मिन् विषये इदं चिन्त्यम् इत्युक्त्वा भौतपूर्वस्य अर्थवत्तां भौतपौर्विकाम् अर्थवत्ताम् आदाय विशब्दः तत्र ग्रहीतुं शक्यते इति नागेशः व्याख्याति। किन्तु एतत् समीचीनं न। यतोहि यस्मिन् समये यस्य शब्दस्य ग्रहणं भवति तादृशस्य तत्रस्थाम् एव अर्थवत्तां गृहीत्वैव तस्य ग्रहणं करणीयम्। बहुवि इत्यत्र वि इति पदं यत् वर्तते तत् अनर्थकमय समुदायघटकत्वात् फलतः तत् अनर्थकता वस्तुतः एव बहुत पूर्वम् अर्थवत्ताम् आदाय तस्य ग्रहणं न कर्तुं शक्यते इति धियैव
भाष्यकारेण अत्र वि इति पदस्य तो तत्र अदृष्टोपचारः इति विषये लिखितवान् इत्थं वक्तुं शक्यते। तो इत्थम् एतस्य सूत्रस्य व्याख्यानं भगवता भाष्यकारेण विहितम्। अग्रे अन्य सूत्रं वर्तते आंगो दोरास्य विहरणे एतत् सूत्रमस्ति। एतस्य सूत्रस्य अर्थः वर्तते आंग पूर्वकात् आतेः मुख विकसनात् अन्यत्रार्थे वर्तमानात् आत्ते पदं स्यात्। अत्र आस्य विहरणे इति लिखितं वर्तते। अनास्य विहरणे अर्थात आस्य विहरणे अर्थे चेत वर्तते तदा तत्र आत्मपदं न भवति इति तात्पर्यम्। आस्य विहरणं नाम मुखस्य तत्र मुखस्य व्यादानं मुखस्य व्यादानं यत्र भवति तत्र एतस्य सूत्रस्य प्रवृत्तिः न भवति। व्याददाति इति भवति, मुखं व्याददाति, अत्र मुखस्य व्याहरणं भवति इति कृत्वा अत्र एतस्य सूत्रस्य प्रवृत्तिः न भवति। किन्तु यदा आङ् पूर्वक दा इति धातुः तत्र तस्मिन् अर्थे वर्तते, आदानार्थे न मुखविक्षणार्थस्य भिन्नार्थे वर्तते, तदा तस्मात् आत्मनः पदस्य नियोनं भवति इति तात्पर्यम् एतस्य वर्तते। अतएव वृत्तौ भगवता भट्टोजी दीक्षितेन लिखितम् आङ् पूर्वकात् तत्र दातेः मुखविकसनात् अन्यत्रार्थे वर्तमानात् आत्मपदं स्यात् विद्याम् आदत्ते इत्यत्र उदाहरणं दत्तं वर्तते। अनास्य इति किं मुखं व्याददाति, आस्य ग्रहणम् अविवक्षितं विपादिकां व्याददाति एवं रूपेण तत्र सिद्धान्तकौमुद्याम् उदाहरणम् अत्र दत्तं वर्तते। तत्र मुखस्य अगर केवलं व्यादाने एव तत्र हि विपादिकां व्याददाति इत्यत्रापि न भवति। अनास्य ग्रहणे आस्य ग्रहणस्य अविवक्षितत्वात् यदा उच्यते तदा एवं रूपेण तथा व्याख्यानम् अत्र दत्तम्। भाष्यकारः अत्र किं विचारयति इतावत् वयं पश्यामः। आंगो दो व्यसनक्रियस्य इति वार्तिकम्। आंगो दो अव्यसनक्रियस्येति वक्तव्यम्। इहापि यथा स्यात् विपादिकां व्याददाति कूलं व्याददाति। तो आंगः दः अव्यसनक्रियस्य। अव्यसनक्रियस्य इति किं तात्पर्यम्? व्यसनं विभागः, विकसनम् इत्यर्थः। केवलः विहरण शब्दः उपादीयमानः पाद विहरणं गम्यति आस्य ग्रहणं सूत्रे कृतं वर्तते। केवलं विहरणं यथा तत्र व्यसनं तत्र अव्यसनक्रियस्य इति कथितं वर्तते। व्यसनं विभागः, विकसनम् इत्यर्थः। केवलः विहरण शब्दः यदा उपादीयते तदा पाद विहरणं गमयति इति अत्र आस्य ग्रहणं कृतं वर्तते। येन आस्यस्य यदा विहरणं भवति तदैव एतस्य प्रवृत्तिर्न भवति, अन्यत्र तु भवति इत्यर्थः। केवलः व्यसन शब्दः दुःखादिषु वर्तते। केवलं व्यसन शब्दः यदा उच्यते तदा तत्र दुःखादिषु वर्तते इति अत्र क्रियाग्रहणं कृतं वर्तते। अतः इत्थं वक्तव्यं। तेन किं स्यात्? विपादिकां व्याददाति कूलं व्याददाति इत्यत्रापि निषेधः प्रवर्तते। अन्यथा मुखं व्याददाति इत्यत्रैव निषेधः स्यात्। विपादिकां व्याददाति कूलं व्याददाति अत्र निषेधः न स्यात्। अत्र तु एतस्य सूत्रस्य प्रवृत्तिः स्यादेव इति विचारः। प्रश्नः भवति किम् एतत् एवं रूपेण वक्तव्यं वा न वा वक्तव्यम्? अर्थात् अत्र सूत्रे आंगो दोनास्य व्यसनक्रियस्य इत्येव सूत्रं स्यात्। आंगो दोनास्य विहरणे इति सूत्रं न स्यात् वा?
किम तत्तर्हि वक्तव्यम, भाष्यकार कथयति न वक्तव्यम। इह आंगो दोनास्य इति यथा सिद्धम, अर्थात अत्र सूत्रे आंगो दोनास्य इति यत् लिखितं वर्तते अनेनैव सिद्धं स्यात्। कथं सिद्धं भवति? उच्यते तावत् सोऽयमेवं सिद्धे सति यत् विहरण ग्रहणं करोति तस्यैतत् प्रयोजनम् आस्य विहरण समान क्रियादपि यथा स्यात्। अर्थात आंगो दोनास्य इत्येव सूत्रं भवेत्। अर्थात आस संबंधी विषये यदा आंग पूर्वक दा धातोः प्रयोगः भवति तत्र आस्य भिन्न विषये यत्र आंग पूर्वक दा इति धातोः प्रयोगः भवति तत्रैव आत्मनेपदस्य नियमनं भवति। यत्र आस्य संबंधी विषये आंग पूर्वक दा धातोः प्रयोगः भवति तत्र आत्मनेपदस्य नियमनं न भवति। एतस्य ज्ञानं स्यात्। अनन्तरं विहरणे इत्यस्य आवश्यकता नास्ति। विहरणे यत् पृथक्तया तत्र गृहीतं वर्तते तेन स्वयमेव एतत् सिद्ध्यति। तस्य एतत् प्रयोजनं वर्तते आस्य विहरण समान क्रियाः याः सन्ति ताः सर्वाः क्रियाः तत्र गृह्यन्ते। आस्य विहरण समान क्रियादपि यथा स्यात् यथा जातीयकाः चास्य विहरण क्रियाः तथा जातीयका अत्रापि तथा आस्य विहरणे तथा भवति तथैव पादविवाहिकाः तथा विहरणं भवति कूलस्य तथा विहरणं भवति इति कृत्वा तासामपि ग्रहणं स्वयमेव भवति। अग्रे उच्यते स्वांग कर्मकाच्च। स्वांग कर्मकाच्चेति वक्तव्यम्। इह माभूत व्याददते पिपीलिकाः पतंगस्य मुखम्। अर्थात् तत्रापि करणीयं भवति यत् स्वांग कर्मकत्वम् अपि तत्र गृहीतव्यं वर्तते। तेन भिन्न क्रियायाः तत्र प्रयोगः भवति तत्र न भवति निषेधः। यथा व्याददते पिपीलिकाः पतंगस्य मुखम्। अत्र यद्यपि मुखस्य विहरणं वर्तते किन्तु स्वांग कर्मकं नास्ति, भिन्न कर्म। यतोहि अत्र मुखं पिपीलिकायाः नास्ति अपि तु पतंगस्य वर्तते। तो स्वांग कर्मकत्वस्य अभावात् अत्र निषेधः न तथात्र अन्यत्र न्यूनं भवति। एवं रूपेण सम्यक्तया अत्र वर्तते। अत्र उच्यते स्वांग इत्यनेन कस्य ग्रहणं करणीयम्? स्वम अंगम स्वांगम न तो पारिभाषिकम। अत्र स्वम अंगम इति स्वांगम गृह्यते, पारिभाषिकम न गृह्यते। अद्रवम मूर्तिमत् स्वांगम, अद्रवम मूर्तिमत् स्वांगम अत्र वर्तते। अर्थात अद्रवम मूर्तिमत् स्वांगम इत्यस्य पारिभाषिकस्य एतस्य स्वांग शब्दस्य ग्रहणं नास्ति। अद्रमूर्ति स्वांगम इत्यनेन अपि स्वमंगम स्वांगम इति स्वांग शब्दस्य तथा प्रयोगः करणीयः भवति। एवं अत्र तेन परकीयास्य मुख विहरणे विधिरेव अत्र निषेधः न प्रवर्तते इत्यर्थः। अग्रे अत्र वर्तते सूत्रं क्रीडोनुसंपरिभ्यश्च इति सूत्रं वर्तते। अनुपूर्वकात् संपूर्वकात् परिपूर्वकात् क्रीड धातोः तत्र आत्मनेपदस्य नियमनं भवति इति सूत्रात्। एतस्य सूत्रस्य विषयेपि भूयान् विचारः अत्र वर्तते। किञ्च तत् विचार्यते। अत्रापि तथैव यथा तत्र विपरीभ्यां जेहि इति सूत्रविषये विपराभ्याम् इति उपसर्गग्रहणं करणीयं तथैव अत्रापि अनुसंपरि परि इति शब्देन उपसर्ग विषयस्य ग्रहणं करणीयम्। उपसर्गग्रहणं कर्तव्यं। यमाभूत अनुक्रीडति माणवकम्। अत्र अनुक्रीडति माणवकम् इत्यत्र अनुशब्दः यः वर्तते तस्य अत्र कर्मप्रवचनीय संज्ञा भवति। यस्य कर्मप्रवचनीया संज्ञा भवति तस्य उपसर्ग संज्ञा न भवति इति दृश्यते। अस्मात् हेतोः उपसर्ग संज्ञकं यत्
अनुवर्तते संपर्तते परिवर्तते तस्यैव अत्र ग्रहणं भवति। कर्मचनीय संज्ञकस्य अनुपरि इत्यनयोः ग्रहणं भवति। यतोहि सम इत्यस्य तु तत्र कर्मचनीय संज्ञा न भवति, किन्तु अनु इत्यस्य परि इत्यस्य भवति। प्रतिपरि अनुवा एवं रूपेण तत्र विचारितमस्ति। फलतः लक्षणेत्थं भूताख्यान भाग वीप्सा प्रतिपरि अनुवा इति सूत्रं वर्तते। तत्र प्रतिपरि अनु एतेषां तत्र उपसर्ग संज्ञां प्रबाध्य तत्र कर्मचनीय संज्ञा जायते। फलतः कर्मचनीय संज्ञकाभ्याम् कर्मचनीय संज्ञकयोः अनुपरि इत्यनयोः ग्रहणं न भवति इत्यर्थः। अतएव अत्र प्रश्नः उपसर्गग्रहणं कर्तव्यम् इदमाभूत् अनुक्रीडति माणवकम्। एतस्मिन् विषये तथैव अत्र प्रतिपादयति। अनुक्रीडति माणवकम् इत्यत्र तृतीयार्थः अनुः वर्तते। अतः तत्र तृतीयार्थे प्रवचनीय संज्ञा भवति। माणवेन क्रीडति इत्यर्थः इत्यस्य तात्पर्यं भवति अनुक्रीडति माणवकम् इति। अग्रे उच्यते सम विषये समः अकूजने। समः अकूजन इति वक्तव्यम्। इह माभूत् संक्रीडन्ति शकटानि। अर्थात सम पूर्वक क्रीड धातु कूजने अर्थे वर्तते। तो कूजनार्थे वर्तमानस्य अत्र सम इत्यस्य ग्रहणं न स्यात्। एतदर्थम् अत्र तथा उच्यते यत् समो अकूजने तेन संक्रीडन्ति शकटानि इत्यत्र आत्मनेपदं न भवति। एकमेव आगमेः क्षमायाम्। आगमेः क्षमायाम् उपसंख्यानं कर्तव्यम्। माणवक आगमयस्व तावत्। तो अत्र आगमेः क्षमायाम् अर्थात आंग पूर्वक गम धातोः तत्र क्षमायार्थे वर्तमानात् तस्मात् तत्रापि आत्मनेपदस्य नियमनं भवति। तेन माणवक आगमयस्व इत्यत्रापि आत्मनेपदस्य विधानं जायते। एवं शिक्षेर जिज्ञासायाम् अर्थात् शिक्ष धातुः यदा जिज्ञासे अर्थे वर्तते तदा तस्मादपि आत्मनेपदस्य नियमनं भवति। विद्यासु शिक्षते धनुषु शिक्षते इत्यत्र एवं विचारः अत्र भवति। एतस्मिन् विषये किञ्चित् विचारः शिक्षेर जिज्ञासायाम् इति वार्तिक विषये कश्चन विचारः वार्तिक कैयटस्य वर्तते। केचिदाहुः शकिः सन्नन्तो गृह्यते इति विध्यर्थमिदं क्रियाविषयकश्च शकिः प्रयुज्यते भोक्तुं शक्नोति शयितुं शक्नोति इति प्रयोगदर्शनात्। इह तु जिज्ञासा विषयः शकिर्गृह्यते विद्यां जिज्ञासितुं घटते इत्यर्थः। आत्मनेपदेनैव जिज्ञासायाः अवगमात् जिज्ञासितुम् इति न प्रयुज्यते। अन्ये तु शिक्ष विद्योपादाने इत्यस्य ग्रहणं नियमार्थं वर्णयन्ति। विधेरेव जायस्तत्वात् सन्नन्त शक ग्रहणं न्याय्यम्। एवं रूपेण कथयति तत्र शक धातोः यदा तत्र शन प्रत्ययः क्रियते तदा तस्य शिक्षते इति रूपं स्यात्। अत्र वस्तुतः शिक्ष धातोः ग्रहणं नास्ति। शिक्षेर जिज्ञासा इति कथनस्य तत्र आवश्यकता नास्ति। एवं रूपेण कैयटः तस्य तत्र विषये एवं तत्र विचारयति। एतस्य विषये नागेशभट्टेनापि किञ्चित् तत्र भिन्नतया नोक्तम्। फलतः एते सर्वे स्वीकुर्वन्ति शिक्षेर जिज्ञासायाम् इति वार्तिकस्य आवश्यकता नास्ति। अपितु शक धातोः अत्र जिज्ञासा विषये तस्य प्रयोगस्य दर्शनात् सन्नन्ता शक धातोः एव प्रयोगः अत्र वर्तते इति ते द्वौपि कथितवन्तौ। हरते किरतेर हर्ष जीविकाकुलाय करणेषु क्री धातु यस्य किरते इति रूपं भवति। किरति इति रूपं भवति। अत्र क्री विकरणे क्री अत्र क्री धातोः हर्ष विषये
जीविका विषये कुलायकरणे विषये तत्र आत्मनेपदस्य नियमनं भवति। यदा अवस्किरते वृषो हृष्टः, अत्र अपस्किरते वृषो हृष्टः, अत्र अपपूर्वक क्रीधातोः अत्र आत्मनेपदस्य नियमो भवति। एवं अवस्किरते कुक्कुटो भक्षार्थी, अत्र जीविका विषये वर्तते। अवस्किरते श्वा आश्रयार्थी, अत्र कुलायकरणं नाम आश्रयग्रहणम्। अत्र कुलायकरणे अर्थात आश्रयग्रहणं, तो आश्रयग्रहणे विषये अत्र अपस्किरते इति रूपं भवति। फलतः किरतेर्हर्ष जीविका कुलायकरणेषु एतेषु अर्थेषु एतस्य आवश्यकता वर्तते, अर्थात अत्र क्रीधातोः आत्मनेपदस्य नियमनं जायते इत्यर्थः। हरतेर्गत ताच्छिल्य, ह्री धातु ह्रीहरणे धातु गत इत्यर्थे ताच्छिल्य इत्यर्थे उपसंख्यानं कर्तव्यम्। पैतृकम् अश्वा अनुहरन्ते, मातृकम् गावः अनुहरन्ते, तत्र गत ताच्छिल्य, गत ताच्छिल्य गमन, तत्र गतम गमनम, गमनस्य ताच्छिल्ये तस्य अनुकरणे। तो पैतृकम अश्वा अनुहरन्ते, ये अश्वा सन्ति तेषु स्वः पितुः तत्र तेषां तत्र अनुकरणं कुर्वन्ति, यथा तथा स्वभावकाः ते भवन्ति इति कृत्वा अत्र तेषां तथा प्रयोगः अत्र वर्तते। अश्वा पैतृकम् अश्वा अनुहरन्ते, मातृकं गावः अनुहरन्ते, मातृकाः तत्र गावः तत्र मातृ, यथा तत्र तस्याः मातुः तत्र अधिकं दुग्धं ददाति स्म, तथा एता अपि गावः अधिकं दुग्धं ददति। एवं रूपेण तादृशः व्यवहारः अत्र जातः भवति। एवं तो मातृकं गावः अनुहरन्ते। एवं अत्र अनुपूर्वक ह्री धातुः अपि यद्यपि किमपि सूत्रं तस्य आत्मनेपदस्य नियामकं नास्ति, तथापि अत्र नियमनं भवति अनेन वाक्येन। एवं आशिषीनाथः, नाथ्रि धातुः याञ्चोपतापैश्वर्याशिषुः, एवं रूपेण नाथ्रि धातुः बहुषु अर्थेषु वर्तते। तत्र आशिष अर्थे नाथ धातोः तत्र आत्मनेपदस्य नियमनं भवति। सर्पिषो नाथते, मधुनो नाथते, अर्थात् सर्पिषः गृहे सन्तु, गृहे अस्तु, सर्पिषः गृहे स्थितिर्स्यात् इति आशीर्वादं ददाति। मधु तत्र गृहे स्यात् इति आशीर्वादं ददाति। एवं सर्पिषो नाथते मधुनो नाथते इति प्रयोगः भवति। एवं आंग नु प्रच्छयो, आंग पूर्वक नु धातु, आंग पूर्वक प्रच्छ धातु, अनयोः अपि एताभ्यां धातुभ्यां तत्र आत्मनेपदस्य उपसंख्यानं वर्तते, आत्मनेपदस्य नियमनं भवति। तेन आनुते शृंगालः आपृच्छते गुरुम् इति रूपं जायते। एवं शप उपलम्भने, शप धातुः उपलम्भनार्थे यदा भवति तदा तस्मात् आत्मनेपदस्य नियमनं जायते। यथा अत्र देवदत्ताय शपते यज्ञदत्ताय शपते। तो अत्र एतस्मिन् सूत्रे यद्यपि अनुपूर्वक संपूर्वक परिपूर्वक क्रीड धातोः हि आत्मनेपदस्य नियमनाय अत्र कथितं वर्तते, किन्तु भगवता भाष्यकारेण अथ च वार्तिककारेण बहवः धातवः अत्र गृहीताः, येभ्यः आत्मनेपदस्य नियमनं भवति। तत्र पूर्वं संपूर्वक कूज धातोः ग्रहणं, नहीं तत्तु अन्यत्, तत्र तो अकूजने तत्र संपूर्वक क्रीड धातोः ग्रहणं कृतं वर्तते। आगम आंग पूर्वक गम धातोः क्षमा विषये तत्र आत्मनेपदस्य नियमनं। जिज्ञासा विषये शिक्षा धातोः। हर्ष जीविका कुलायकरणेषु अर्थेषु तत्र क्री धातोः तत्र ग्रहणं कृतं वर्तते। गत ताच्छिल्यार्थे ह्री धातोः ग्रहणं वर्तते, आत्मनेपदस्य नियमनं भवति। आशिष अर्थे नाथ धातोः तत् ग्रहणं वर्तते।
एवमेव आंग पूर्वक नु धातोः प्रच्छ धातोः अपि ग्रहणं वर्तते आत्मदर्शनीय मनाय शप धातोः अपि ग्रहणं यद् ग्रहणं वर्तते यत्र भगवता सूत्रकारेण एतस्मिन् विषये कमपि नियमं तत्र न दर्शितं वर्तते नियमः कश्चन न दर्शितः वर्तते भगवता तत्र सूत्रकारेण अतएव एतेषां ग्रहणम् आवश्यकं भवति इति अत्र पूरणं भवति एतदेव व्याख्यानं तत्र उत्तरोत्तर मुनीनां प्रामाण्यमिति विषये कथितं वर्तते यतोहि तस्मिन् समये पाणिनि समये एतेषां धातूनां प्रयोगः एवं भूतः आत्मपद विषये मन्ये नासीत् कात्यायन समये एतेषां धातूनां तथा प्रयोगः शिष्टैः कृतः अभवत् अस्माद् हेतोः एते धातवः गृहीतः आत्मपद नियमनाय वार्तिककारेण तेषां समर्थनं भगवता भाष्यकारेणापि विहितं वर्तते इत्थं विचारः अत्र कृतः वर्तते एतस्मिन् विषये अत्र कैयटस्य कश्चन विचारः वर्तते तत्र शप उपलम्भने इति विषये किमस्ति तावत् तत्र शपतिः उपलम्भनं प्रकाशनम् तत्र शप उपलम्भने इति वर्तते उपलम्भनं नाम किं यद्यपि अत्र प्रयोगः दत्तः देवदत्ताय शपथे देवदेवताय शपथे अत्र किन्तु उपलम्भनम् अत्र वर्तते उपलम्भन इति शब्दस्य कः अर्थः कैयटः वदति उपलम्भनं प्रकाशनम् देवदत्ताय शपथे अर्थात् देवदत्ताय स्वकीयम् आशयं प्रकटयति देवदत्तः जानातु मदीयम् आशयम् इत्यर्थं तत्र देवदत्ताय कथयति स्वकीयम् आशयं प्रकाशयति इत्यर्थः उपलम्भनं प्रकाशनम् एवं अत्र कथयति श्लाघ नुङ् इति संप्रदान संज्ञा अत्र भवति श्लाघ नुङ् इत्यादि सूत्रेण अत्र संप्रदान संज्ञा भवति गीप से माने विवदन्ते गीप से माने विषये तत्र विवादः वर्तते केचिदाहु यस्याः आख्यायते स्वसंप्रदानम् य आख्यायते स इत्यन्ये यस्याः आख्यायते यस्य विषये कथयन्ति तत्र ससंप्रदानो भवति य आख्यायते स इत्यन्ये केचन कथयन्ति यः आख्यायते यः तत्र कथ्यते सः संप्रदान संख्या भवति एवं रूपेण केषाञ्चित् अन्येषां विचारः अत्र कश्चन विचारः उद्योतकारस्यापि समागतः तदुच्यते सः कथयति अस्तु आक्रोशे देवदत्तं ज्ञापयति अर्थात् आक्रोशे देवदत्तं ज्ञापयति इति भवतु नाम किन्तु अस्ति तत्त्ववेदन पूर्वकं तत्प्रत्याख्यापनाय ब्राह्मणादेः क्वचित् हस्तादिना साक्षात् स्पृशरूपो मानस्पृशरूपे वा शपथे तत्र विप्रैः शपे क्षात्रधर्मेण शपे इत्यादि तृतीया तु कर्मणोपि करणत्व विवक्षा अत्र अस्त्याक्रोशे देवदत्ताय शपथे इत्यत्र देवदत्तं शपथ इत्यर्थे एवं रूपेण तत्र आगतं निंदा अर्थे अत्र वर्तते तत्त्ववेदन पूर्वकं तत्प्रत्याख्यापनाय ब्राह्मणादेः क्वचित् हस्तादिना साक्षस्वरूपे वा मानस्पर्शरूपे वा शपथे अत्रापि तथा भवति तत्र एवं विप्रैः शपे क्षात्रधर्मेण शपे इत्यादौ तृतीया तु कर्मणोपि करणत्व विवक्षा कर्मः अपि करणत्व विवक्षा तृतीया भवति अस्ति प्रकाशने यत्र प्रकाशनार्थः वर्तते तात्पर्यं शप धातोः अनेकाः विभक्तयः भवन्ति
तत्र आकोशे देवतत्त्वं शपेति तत्र द्वितीया भवति। अस्ति तत्त्वाभिधान पूर्व तत्प्रत्याख्यान ब्राह्मणादि क्वचित् साधना साक्षात् स्मरते स्मरस रूपो वा शपते तत्र विप्रैः शपेक्षा धर्मेण शपे अत्र तृतीया दृश्यते एवं प्रकाशनार्थे तत्र चतुर्थी दृश्यते। कथयति इत्यर्थः तत्र शप्ते अर्थात् प्रकथयति तत्र स्वरिते तत्त्वात् सिद्धे अकर्तव्य यद्यपि स्वरितेतः कर्तव्य क्रियाफले अत्र भवितुमर्हति तथापि अत्र अकर्तृगामी क्रियाफल विषये एतत् वर्तते इति कथनस्य आशय तद् प्रकाशनार्थे एव उपलम्भनं प्रकाशनम् इति विषये नागेशः व्याख्याति यद्देवं शपते ण्यन्त जानात्यर्थत्वेन द्विकर्मकत्वे देवदत्तं शपते इत्यापत्ति अत आह। अत्र यद्यपि एवं शपते ण्यन्त जानाति ण्यन्त शपयति इति ण्यन्त धातोः शप धातोः तो द्विकर्मकत्वे देवदत्तं शपते इति रूपस्य सिद्धि स्यात् अतएव उच्यते श्लाघ्नो स्था शपाम इत्यादि सूत्रेण अत्र चतुर्थी पर संप्रदानत्वं वर्तते चतुर्थी जायते। ननु ज्ञापयितुम् इष्टः संप्रदानत्वं ज्ञापयितुम् इष्टं चाणौ कर्मैव न तुणौ इत्यासं केचित् इत्यनेन कल्पितं वर्तते। इत्थं तत्र यद्यपि क्वचित् नागेश भट्ट कैयटयोः मध्ये कश्चन मतभेदः नास्ति सामान्य रूपेण व्याख्यानं वर्तते किन्तु नागेश भट्टः काशिका ग्रन्थस्य तत्र खण्डनम् अवश्यमेव विहितं वर्तते। काशिकाकारेण तत्र उक्तम् उपलम्भनं शपथ इति व्याख्यातं तच्चिन्त्यम् उपलम्भन शब्दस्य योगेन प्रकाशनार्थकत्वात् शपथे रूढिकल्पने न मानम् एवं रूपेण तत्र समाधानं दत्तम् कैयटेन तत्र नागेशभट्टेन काशिका ग्रन्थम् उत्थाय तस्य खण्डनमिधा तथा व्याख्यातवान्। अग्रे तत्र सूत्रमस्ति समप्रविभ्यस्थ इति सूत्रं वर्तते। एतस्यापि तथैव अर्थः वर्तते समपूर्वकात् अपूर्वकात् प्रपूर्वकात् विपूर्वकात् स्था धातोः आत्मनेपदस्य नियमनं भवति तेन संतिष्ठते अवतिष्ठते प्रतिष्ठते वितिष्ठते एवं एतस्य सूत्रस्य प्रयोगाः भवन्ति। अत्र भाष्यकारः वार्तिककारः कथयति आङ्गः स्थ प्रतिज्ञाने अर्थात् आङ् पूर्वक स्था धातोः प्रतिज्ञाने अर्थेपि आत्मनेपदस्य नियमनं भवति तेन आतिष्ठते इत्येव आतिष्ठते नाम प्रतिजानाति इत्यर्थेपि आत्मनेपदं भवति। एतस्मिन् विषये भाष्यकारः एतद् वार्तिकं व्याचक्षाति कथयति आङ्गः स्थः प्रतिज्ञाने इति वक्तव्यम्। आङ् पूर्वक स्था धातोः प्रतिज्ञाने अर्थे आत्मनेपदस्य नियमनं भवति। अस्ति सकारम् आतिष्ठते अस्ति सकारम् आतिष्ठते इति तत्र विग्रहं उदाहरणं तस्य उक्तवान् आगमौ गुणवृद्धि आतिष्ठते आगमौ गुणवृद्धि आतिष्ठते अत्रापि अयमपि प्रयोगः एव एतस्य सूत्रस्य विकारौ गुणवृद्धि आतिष्ठते आगमौ गुणवृद्धि आतिष्ठते विकारौ गुणवृद्धि आतिष्ठते एतदपि उदाहरणम् एतस्य सूत्रस्य। तो इत्थम् एतानि उदाहरणानि यानि सन्ति तानि विलोक्य अत्र आङ्गः स्थ प्रतिज्ञाने इति वार्तिकं पृथक्तया भगवता कात्यायनेन अत्र उक्तं वर्तते। तेन इत्थं विचारणीयमस्ति यत् स्थ इति सामान्य रूपेण तस्य तत्र अर्थ विशेषे एतत् सूत्रं स्था धातोः आत्मनेपदस्य नियमनं विधाति किन्तु प्रतिज्ञाने अर्थे आङ् पूर्वकात् स्था धातोः अपि आत्मनेपदस्य नियमनं जायते।
अग्रे तत्र अपरं सूत्रं वर्तते उदोनूर्ध्वकर्मणि। उदोनूर्ध्वकर्मणि यत् सूत्रमस्ति तत् कथयति उत्पूर्वकात् तत्र स्था धातोः आत्मपदस्य नियमः भवति, किन्तु अनूर्ध्वकर्मणि यत्र ऊर्ध्वकर्म न भवेत्। अत्र वार्तिककारः कथयति उद ईहायाम् उद यः भवेत् तर्हि ईहा इत्यर्थस्य द्योतकः स्यात् इति। तेन किं स्यात्? इह माभूत् उत्तिष्ठति सेना। तत्र उद ईहायाम् तत्र अनिहा इत्यर्थे तत्र तस्य न भवति, अतएव उत्तिष्ठति सेना अत्र उत्थाने अर्थे वर्तते, इहार्थे नास्ति। इति कृत्वा अत्र उत्तिष्ठति सेना इत्यत्र आत्मनेपदस्य नियमनं न भवति। अत्र प्रश्नः भवति तर्हि एतस्य उदाहरणं किं स्यात्? किम् एतस्य उदाहरणम् इति प्रश्ने अत्र उच्यते। एतस्य उदाहरणम् अत्र वर्तते, कथयामि तावत्। एतस्य उदाहरणम् अत्र वर्तते उदोनूर्ध्वकर्मणि इत्यस्य मुक्तौ उत्तिष्ठते। मुक्तौ उत्तिष्ठते इति वर्तते। अत्र मुक्ति विषये कांक्षते इत्यर्थः। इत्थम् अत्र अनूर्ध्वकर्मणि एतस्मिन् अर्थे वर्तते, ऊर्ध्वकर्मणि अर्थे नास्ति। अत्र प्रयोगः भिन्नः न भवति, अयमेव प्रयोगः भवति इति स्वीक्रियते। इत्थम् अत्र विचारः सञ्जातः। अत्र कश्चन अन्यः विचारः नास्ति। अग्रे तत्र सूत्रं वर्तते उपान मंत्रकरणे। उपान मंत्रकरणे इति सूत्रस्यापि अर्थः वर्तते यत् अत्र उपात् अत्र उपपूर्वकात् स्थाधातोरपि तत्र आत्मनेपदस्य नियमः भवति, किन्तु कस्मिन् अर्थे? मंत्रकरणात्। सिद्धान्तकौमुद्याम् एतस्य उदाहरणं वर्तते आग्नेयाग्निध्रम उपतिष्ठते। तो आग्नेध्रम उपतिष्ठते अत्र तादृश मंत्र प्रयोग विषये अत्र उपपूर्वकात् स्था धातोः अत्र आत्मनेपदस्य नियमनं जातं वर्तते। अत्र वार्तिककारः किञ्चित् पृथक्तया व्याख्यानं विदधाति। सः कथयति उपादेव पूजा संगतकरणयोः, अर्थात् उपपूर्वकात् स्था धातोः तदैव आत्मनेपदस्य नियमनं भवति यदा देवपूजा विषये तस्य प्रयोगः स्यात् अथवा संगतकरण विषये तस्य प्रयोगः स्यात्। उपादेवपूजा संगतकरणयोः इति वक्तव्यम्। आदित्यम् उत्तिष्ठते, अत्र आदित्यस्य उपासनां विदधाति, पूजनं विदधाति इत्यस्य अर्थे अत्र आदित्यम् उत्तिष्ठते इति प्रयोगः भवति। एवं चन्द्रमसम् उत्तिष्ठते, चन्द्रमसः पूजनादिकं विदधाति इत्यस्य अर्थः प्रतीयते। संगतकरण विषये रथिकान् उपतिष्ठते, आश्वरोहान् उपतिष्ठन्ति। एवं विषये तत्र संगतकरण विषयेपि एतस्य प्रयोगः भवति। अनेन ज्ञायते यदि उपपूर्वकात् स्था धातोः मंत्रकरण विषये, देवपूजा विषये, संगतकरण विषये अर्थात एषु त्रिषु अर्थेषु विद्यमानात् उपपूर्वकात् स्था धातोः तत्र आत्मनेपदस्य नियमनं भवति। बहूनाम्यप्य चित्तानामेको भवति चित्तवान् पश्यवान्यर्सैन्येऽस्मिन् यदर्कम् उपतिष्ठते। मैवं मंस्था सचित्तोय मेषोऽपि हि यथा वयम् एतदप्यस्य कापेयं यदर्कमुपतिष्ठति इति पद्यद्वयं प्रयोगाय भगवता भाष्यकारेण दत्तं वर्तते। अर्कमुपतिष्ठते, अर्कमुपतिष्ठते। अत्र यत् अर्कमुपतिष्ठति इत्यप्रयोगः
वयं संसा सचित्वयमेमापि यथा वयम् एतदप्यस्य कापेयं यदर्कमुपतिष्ठति इत्यप्रयोगः वर्तते। अर्कम् उपतिष्ठति अर्थात अर्कम् उपतिष्ठति अर्कस्य समीपे गच्छति इत्यर्थः। तो अत्र देव पूजार्थे नास्ति। अतः कापेयम् उपतिष्ठति कापेयं यत् अर्कम् उपतिष्ठति इत्यत्र समीपं गच्छति इत्यर्थे वर्तते। अथ च अर्कम् उपतिष्ठते पूर्वं तत्र पूजायाम् अर्थे वर्तते। तो पूजार्थे तत्र उपतिष्ठते इति भवति। अत्र तत्र प्रापणार्थे अर्थात् अत्र गमनार्थे तत्र उपतिष्ठति इति प्रयोगः भवति। तो एवं एतस्य प्रयोग विषये अत्र प्रयोजनं दत्तं वर्तते। अपर कश्चन कस्यचित् अन्यस्य विषये अत्र प्रतिपादयति। तत्र वार्तिककारः उपादेव पूजा संगत करण मित्र करण पथिषु एतेषु अर्थेषु तत्र उपूर्वकातस्था धातोः आत्मपदस्य नियमो भवति। उपाद देव पूजा संगत करण मित्र करण पथिषु पथ विषये देव पूजा संगत करणयोः उदाहृतम्। मित्र करणे रथिकान् उपतिष्ठते इति मंत्रकरण। अश्वरोहान् उपतिष्ठति इति मित्रकरण विषये। पथिषु अयं पंथः सुघ्नम् उपतिष्ठते अयं पंथः साकेतम् उपतिष्ठते इति पथि विषये वर्तते। अतः अत्रापि आत्मनेपदस्य नियमनं भवति। अत्र संगत करणं मित्रकरणयोः मित्रकरणम् अत्र अनयोः कः भेदः इति तव यतो हि संगतकरणं संगतिकरणं मित्रकरणं संगतिकरणमेव भवति। फलतः संगतकरण इति पदेनैव मित्रकरण इत्यस्यापि क्रोडीकरणं भवेत्। मित्रकरण इति पृथक्तया ग्रहणं कथं वर्तते इत्यपि काचन तत्र शंका भवितुमर्हति। तस्मिन् विषये कैयटः सम्यक्तया व्याख्याति। संगतकरणम् उपश्लेषमात्रम् उपश्लेषमात्रं समीप विधानार्थं केवलं। किन्तु मित्रकरणं तु अनुपलिष्टस्यापि मैत्री सम्बन्धी। यः समीपे नास्ति तेन सहापि तत्र स्नेह स्वरूपं तिष्ठति। एतदर्थं तत्र वा लिप्सायाम् इति अन्यत् वार्तिकं वर्तते। लिप्सायां वा लिप्सायाम् इति वक्तव्यम्। भिक्षुकः ब्राह्मणकुलम् उपतिष्ठति भिक्षुकः ब्राह्मणकुलम् उपतिष्ठति अत्र प्रयोगद्वयम्। अर्थात् लिप्सा विषये विकल्पेन अत्र आत्मपदस्य नियमो भवति। यदात्मपदस्य नियमो भवति ब्राह्मणकुलम् उपतिष्ठते। भिक्षुकः यदा तत्र न भवति भिक्षुकः ब्राह्मणकुलम् उपतिष्ठति प्रयोगत्रयं भवति। इत्थं तत्र भूयान् व्याख्यान विशेषः एतस्य सूत्रस्य वर्तते भाष्यग्रन्थे। यस्य विचारः अत्र सञ्जातः यतो हि समयः नास्ति अन्यस्य सूत्रस्य व्याख्यानस्य। अतः अत्रै विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।